धर्मार्थी धर्मार्थी प्राप्नुयात् धर्मार्थी प्राप्नुयात् धर्मम् अर्थार्थी चार्थमाप्नुयात् धर्मार्थी प्राप्नुयात् धर्मम् अर्थार्थी चार्थमाप्नुयात् चार्थमाप्नुयात् कामानवाप्नुयात् कामी कामानवाप्नुयात् कामी प्रजार्थी चाप्नुयात् प्रजां धर्मार्थी प्राप्नुयात् धर्मम् अर्थार्थी चार्थमाप्नुयात् कामानवाप्नुयात् कामी प्रजार्थी चाप्नुयात् प्रजां धर्मार्थी प्राप्नुयात् धर्मम् अर्थार्थी चार्थमाप्नुयात् कामानवाप्नुयात् कामी प्रजार्थी चाप्नुयात् प्रजां भक्तिमान् भक्तिमान् यस् सदोत्थाय भक्तिमान् यस् सदोत्थाय शुचिस्तद् गतमानसः शुचिस्तद् गतमानसः भक्तिमान् यस् सदोत्थाय शुचिस्तद् गतमानसः once again भक्तिमान् यस् सदोत्थाय शुचिस्तद् गतमानसः सहस्रं वासुदेवस्य नाम एतत् प्रकीर्तयेत् सहस्रं वासुदेवस्य नाम्नाम् एतत् प्रकीर्तयेत् श्लोक भक्तिमान् यस् सदोत्थाय शुचिस्तद्गतमानसः सहस्रं वासुदेवस्य नाम्नाम् एतत् प्रकीर्तयेत् यशः प्राप्नोति यशः प्राप्नोति विपुलं यशः प्राप्नोति विपुलं याति प्राधान्यमेव च याति प्राधान्यमेव च यशः प्राप्नोति विपुलं याति प्राधान्यमेव च अचलां श्रियमाप्नोति it was प्राप्नोति this is श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमं अनुत्तमं प्राप्नोत्यनुत्तमम् अचलं श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम् यशः प्राप्नोति विपुलं याति प्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम्